जन्माद्यस्य यतोऽन्वयादितरतश्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्तत् सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेत्तकृतिभिः शुश्रूषभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः हरये नमः। कालात् गुणव्यतिकरात् कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन् यदृच्छया प्राप्तं विबुभूषुः उपाददे। सः भगवान् परमात्मा सः कालः कर्म स्वभावः प्रकृतिः इति एतत् पदार्थान् पुनः सृष्टिकार्ये स्वयं सः गृह्णाति। स्वेच्छैव तान् पदार्थान् सृष्टिकार्ये सः उपयोगं करोति। परन्तु तदभावे सृष्टिं कर्तुं न शक्यते भगवतः इति नार्थः। किन्तु तानपि पदार्थान् स्वीकृत्य स्वेच्छयैव सृष्टिं करोति, स्वेच्छयैव स्वीकरोति। तावदेव तदभावे सृष्टिं कर्तुं न शक्यते इति भगवतः तदधीनत्वं न कल्पनीयम् इत्युच्यते। कालं कर्म स्वभावश्च मायेशो मायया स्वया आत्मन् यदृच्छया प्राप्तं विबुभूषुः उपाददे। तदेव उच्यते ब्रह्मज्ञाने मुख्यलक्षणं जगज्जन्मादिकारणत्वम् एव इति ज्ञापयितुं इदानीं सृष्टिप्रकारम् आह इत्युक्तम्। कथं वा भगवान् सृष्टिं करोति? प्रकृतिं विहाय सृष्टिं कर्तुं भगवतः किं शक्यते वा? एतत् सर्वं जगत् अस्माभिः यत् जगत् दृश्यते इदानीम् एतत् पुनः जडात्मकं वर्तते। एवञ्च प्रकृतेः परिणामभूतम् एतत् जगत्। एवञ्च प्रकृत्याश्रयत्वं भगवतः वर्तते वा? भगवान् स्वतन्त्रो वा न वा? प्रकृतिं विहाय कथं वा सृष्टिं करोति? एवञ्च जगज्जन्मादिकारणत्वं केवलं भगवतः एव वा? प्रकृतेरपि जगज्जन्मादिकारणत्वं भवति वा? इत्यादि प्रश्नान् मनसि निधाय एतदुच्यते मायेशः सः। माया इत्यस्य लक्ष्मीः इत्यर्थः। मायेशः मायायाः ईशः मायेशः। प्रकृतेरपि ईशः, प्रकृतिः लक्ष्मीः अपि प्रकृतिः, अतः जडप्रकृतिः इत्युच्यते। तस्याः ईशः वर्तते, अतः मायेशः इति लिखितम्। एवञ्च अनेन एकेनैव शब्देन अस्माकं मनसि यश्च सन्देहः आविर्भूतः तस्य सन्देहस्य परिहारः इदानीं कृतः। यतः प्रकृतिः किं स्वतन्त्रा वा इति प्रश्ने न, अयं मायेशः। प्रकृतेरपि अयं ईशः वर्तते। स्वाधीनप्रकृतिं स्वीकृत्य सः जगत्सृष्टिं करोति इत्युक्तम् अत्र। लक्ष्मीपतिः परिणामस्वनिमेषान्ते सृष्टिकाले प्राप्ते यदा सृष्टिकालः आगच्छति तदानीं सः भगवान् विष्णुः विबुभूषुः। विबुभूषुः भवितुम् इच्छा, भवितुकामः इत्यर्थः। विबुभूषुः इति रूपं भवति। अतः बहुधा भवितुकामः विबुभूषुः सः अनादित एव। सः आत्मनि यदृच्छया स्वेच्छया प्राप्तमेव कालं कर्म स्वभावञ्च। कालं स्वीकरोति, कर्म स्वीकरोति,
स्वभावं स्वीकरोति। स्वेच्छयैव प्राप्तमेव स्वेच्छया प्राप्तमेव कालम् अर्थात् सृष्टिकालं कर्म इत्यस्य जीवानां नानाविध अदृष्टम् अनन्तरं स्वभावं सात्विकादि जीव स्वभावं लक्षणं च शब्दात् सगुणत्रयां प्रकृतिं स्वयं सः भगवान् स्वयामायया इति वर्तते। स्वयामायया अर्थात् स्ववशवत्या स्वस्मिन् वशे प्रकृतिः वर्तते। तया प्रकृत्या विशेषतः उपाददे सः उपाददे स्वीकृतवान् इत्यर्थः। अर्थात् किं भवति इति चेत् प्रकृतिं प्रविश्य स्वशक्त्या शोभयामास इत्युक्तं भवति। यदा सृष्टिं कर्तुम् इच्छति भगवान् विष्णुः सृष्टिकाले प्राप्ते सः साक्षात् प्रकृतिं प्रविशति। प्रकृतिं प्रविश्य तत्र क्षोभयामास। यत्रान्यहेत्वभावः स्यात् ईश्वरेच्छादिना विना तदिच्छा हि यदृच्छा स्यात् अतस्तत्र यदृच्छया इति कालकर्मस्वभावादि नित्यया ईशेच्छया सदा प्राप्तमेव विशेषेण दृष्ट्यादौ उन्नयत्यजः इति च ईशो बह्वीः पुरस्सृष्टा दृष्ट्वा तत्रैव बहुरूपतां तत्तन्नियामकतया प्राप्तुं कालादि उपाददे इति बहूनि वचनानि सन्ति। एतेभ्यः वचनेभ्यः न मायामयी सृष्टिः अत्र उच्यते। अर्थात् प्रकृतिः परिणामरूपतां गच्छति तेन जगतः सृष्टिर्भवति इति यत् सांख्यैरुच्यते तादृशी सृष्टिः अत्र न उक्ता। किन्तु प्रकृतिं प्रविश्य सः स्वशक्त्या शोभयामास। स एव जगत्सृष्टिं करोति भगवान् विष्णुः। मायां स्वाधीनां मायां सः स्वीकरोति इत्यर्थः। तदेव उक्तं यत्र अन्यहेत्वभावः स्यात् ईश्वरेच्छादिना विना। अत्र उच्यते यदृच्छया इति वर्तते। आत्मन् यदृच्छया प्राप्तं विबुभूषुः उपाददे इति वर्तते। अस्माभिः एवम् उच्यते यदृच्छया अस्माकं प्राप्तम् इदं वस्तु इत्युच्यते। यदृच्छा नाम अस्माभिः अकस्मात् इदं वस्तु प्राप्तम् इत्युच्यते। इंग्लिश मध्ये किम् उच्यते? somehow it came. There is no meaning. There is no somehow itself it came. We are telling like that. It is not like that. यदृच्छया अकस्मात् इत्युच्यते। आकस्मिकम् इत्युच्यते। अकस्मात् आकस्मिकम्। अकस्मात् इत्यस्य अर्थः कः? अकस्मात् इत्यस्य अर्थः कस्मात् इति कस्मात् प्राप्तम् इति उच्यते। अकस्मात् नाम कस्मात् न भवति इति अकस्मात्, न कस्मात् अकस्मात्। अतः अकस्मात् एतत् सर्वं प्राप्तम् इति अस्माभिः उच्यते। तथा नास्ति, अस्माकं शास्त्रे तथा नास्ति। अकस्मात् किमपि लोके जगति न भवत्येव, एवमेव भवति इत्यर्थः। एवमेव किमपि जगति न भवति, एवमेव भवति सर्वम् इति चेत् एवमेव मां प्रति इदानीं 10 कोटिरूप्यकम् आगच्छेत्, एवमेव। किं कारणं भोः? नैव कारणं मास्तु, एवमेव एवमेव इति किमपि जगति न भवति। अतः अत्र यदृच्छया इति उक्तं किल इत्यस्य
यदृच्छा नाम भगवदिच्छा इत्यर्थः। अतः यदृच्छा नाम सर्वमपि भगवदिच्छयैव भवति। भगवदिच्छां विना किमपि अत्र न चलति। तेन विना तृणमपि न चलति। एकं तृणं वर्तते, अस्मात् प्रदेशात् तत्प्रदेशं यदि गच्छति चेत् तत्र भगवदिच्छायाः कारणत्वम्। भगवदिच्छां विना तृणमपि एकस्मात् प्रदेशात् किञ्चित् दूरमपि न गच्छति। एवञ्चेत् जगत्सृष्टिः यदृच्छया भवति इत्यस्य अर्थः कः? यदृच्छा नाम भगवदिच्छा। अर्थात् तदेव उच्यते, यत्र अन्यहेत्वभावः स्यात् ईश्वरेच्छादिना विना, ईश्वरस्य इच्छां विना अन्यहेतुः न भवति। अतः तदिच्छा हि यदृच्छा स्यात्, तदृच्छा हि यदृच्छा स्यात्। यदृच्छा नाम भगवदिच्छा इत्यर्थः। अतः अतः तत्र यदृच्छया इति। अतएव आत्मन् यदृच्छया प्राप्तं विभुभूषुरुपादते। अर्थात् यदृच्छया प्राप्तम् इत्यस्य अर्थः कः? भगवदिच्छयैव एतत् सर्वं प्राप्तम् इत्यर्थः। कालकर्म स्वभावादि नित्यया ईश इच्छया सदा प्राप्तमेव। कालः समागतः, कर्म आगतं, स्वभावः इत्यादिकं सर्वम् उपयुज्य भगवान् सृष्टिं करोति इति उक्तम्। कालः एवमेव आगतो वा न, जीवस्य कर्मादिकं तदपि भगवदधीनम्। अनन्तरं किं स्वभावः इति वर्तते? जीवानां स्वभावः नानाविधादृष्टं स्वभावं सात्विकादिस्वभावः तदपि भगवदधीनः। एवञ्च कालकर्मस्वभावादि नित्यया ईश इच्छया सदा प्राप्तमेव। विशेषेण सृष्ट्यादौ उन्नयत्यजः। विशेषरूपेण अयमजः। अतएव अत्र उच्यते अज इति उच्यते, न जायते इति अजः। किं भगवतः अपि सृष्टिकाले उत्पत्तिर्वर्तते वा इति चेत् न अजः इति उक्तम्। स तु अजः, तस्य उत्पत्तिर्नास्ति। अन्येषां पदार्थानाम् उत्पत्तिः पुनः एतस्मात् भगवतः सकाशादेव सर्वं भवति। अतः सः अजः इत्युच्यते। इति वचनेभ्यः अतः ईशो बह्वीः पुरः सृष्ट्वा तत्रैव बहुरूपतां तत्तन्नियामकतया प्राप्तुं कालादि उपाददे इति वचनं वर्तते। अतः भगवान् बह्वीः पुरः सृष्ट्वा बहूनां पदार्थानां सृष्टिं भगवान् करोति। अनन्तरं तत्र अन्तः प्रविशति। तदन्तः प्रविश्य तत्र चेष्टां करोति, तत्र क्रियां सृजति। कः? भगवानेव। कुतः तत्र चेष्टा भवति नाम क्रिया कुतः पदार्थेषु भवति? तदन्तः भगवान् वर्तते। अत एव उच्यते तत् सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यत्यच्छाभवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च इति वेदः एवमेव वदति। अतः तत्तन्नियामकतया तत्र तत्र स्थितो विष्णुः तत्तः शक्तिः प्रबोधयन् एक एव महाशक्तिः कुरुते सर्वमञ्जसा इति वर्तते। एकैव महाशक्तिः। सा शक्तिः का? कृष्णरूपा शक्तिः। भगवान् श्रीकृष्णः एव शक्तिः। अतः श्रीकृष्णः सर्वत्रापि प्रवेशं करोति, तत्तद् वस्तु स्वीकृत्य तत्र क्रियां जनयति, स एव सृष्टिम् एवं करोति। तदर्थं किं करोति? कालम् अनन्तरं पुनः सृष्टिकालं स्वीकरोति। अतः इदानीं कुतो वा सृष्टिं न करोति भगवान् इति चेत्
इदानीं वर्तते किल पदार्थः, अतः यदा सृष्टिकालः इति भवति एवञ्च सृष्टिकालं स्वीकृत्य सृष्टिं करोति। एवं बहुविधसृष्टिं कुतः करोति इति चेत् तत्तज्जीवानाम् अदृष्टं स्वीकृत्य तत्तज्जीवैः पूर्वजन्मनि यत् कर्म कृतमस्ति तत्कर्म स्वीकृत्य तदनुसारेण सः सृष्टिं विधास्यति इत्यर्थः। अतः न मायामयी सृष्टिः अत्र उच्यते, अतः स्वयम् एव सृष्टिर्भवति इति विज्ञानिनां कश्चन वादो वर्तते। यः कोऽपि अत्र पुरुषः भगवान् ईश्वरः इति यः कोऽपि नास्ति, स्वयमेव जगत् परिणमति, प्रकृतिरेव परिणता प्रकृतिः जगद्रूपेण भवति इत्यादिकम् उच्यते। तथा न एतदेव षाड्गुण्य इति ग्रन्थे एतत् सर्वम् उक्तम्। अतः अत्र जगत्सृष्टिं भगवान् एव करोति, न प्रकृत्यादिः इत्यर्थः। अतः जगज्जन्मादि कारणत्वं भगवतः श्रीकृष्णस्य एव वर्तते, अन्येषां नास्ति इति उक्तं स्यात्। गुणव्यतिकरात्मक मूलप्रकृतेः महत्तत्वोत्पत्तिप्रकारम् आह कालादि इति पुनः अनन्तरम् उच्यते। भवतां पुस्तके वर्तते वा एतत्? नाहं जाने। कालात् गुणव्यतिकरात् परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत्। आम् वर्तते वर्तते, समीचीनं। साक्षात् एव। कालात् गुणव्यतिकरात् परिणामस्वभावतः कर्मणः जन्म महतः पुरुषाधिष्ठितात् अभूत्। इदानीं किमुच्यते? इदानीं सृष्टिक्रमः इदानीम् उच्यते। इदानीं यदा त्रिगुणेषु वैषम्यं भवति तदानीं कालकर्मप्रभावेन प्रकृत्या महत्तत्वम् उत्पन्नम् इति उच्यते। ज्ञातं वा? प्रथमतः प्रकृतिः प्रकृतेर्महान् इति प्रकृतिसकाशात् महत्तत्वं जायते। महत्तत्वस्य कुतः सृष्टिः इति चेत् त्रिगुणमध्ये सत्त्वरजस्तमोगुणानां मध्ये यदा वैषम्यं भवति, विषमता यदि भवति, तर्हि तदानीं कालकर्मप्रभावेन प्रकृत्या महत्तत्वं सृष्टम् इति उच्यते। तदेव अत्र उच्यते। कालात् गुणव्यतिकरात् परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठितात् अभूत् इति। अस्य श्लोकस्य अर्थः कः? यदा भगवान् सृष्टुम् इच्छां करोति, अर्थात् भगवान् सिसृक्षुः विष्णुः च काल कर्म स्वभाव रजोगुणान् सह आविश्य स एव भगवान् विष्णुः सृष्टये प्रेरकः भवति। सः सृष्ट्यर्थं स एव प्रेरणां करोति। तमोगुणः रजोगुणेन च संयुक्तः अभूत्। इदानीं तमोगुणः वर्तते, रजोगुणः वर्तते, अनन्तरं सत्त्वगुणः वर्तते। सृष्टिकाले किं भवति? कदा महत्तत्वस्य सृष्टिर्भवति? एतत् सर्वम् अतीव इम्पार्टेण्ट् भवति। इति चेत् अत्र उच्यते पुनः तमोगुणः रजोगुणेन च संयुक्तो अभूत्। तमोगुणस्य रजोगुणस्य च मिश्रणम् अभूत्। सः गुणवैषम्यात् अतएव अस्य किमुच्यते? गुणव्यतिकरः इत्युच्यते। गुणव्यतिकरः इत्यस्य अर्थः कः? तमोगुणः रजोगुणेन च संयुक्तः। इदानीम् अयमेव गुणवैषम्यात्मकः गुणव्यतिकरः इत्युच्यते। तस्मात् कालात् इति पञ्चमी तृतीयार्थे
अत्र का अत्र प्रधान स्वभाव द्रव्य ज्ञान क्रियात्मक अत्र काल काल कालात् इति वर्तते कालात् गुणव्यतिकरात् इति वर्तते कालात् इति पञ्चमी वर्तते पञ्चमी पुनः तृतीयार्थे पञ्चमी इति ज्ञातव्यम् एवञ्च कालेन इत्यर्थः एवञ्च तमोगुणः रजोगुणेन यदा संयुक्तो अभूत् तदानीं गुणवैषम्यात्मकः गुणव्यतिकरः तस्मात् कालेन अर्थात् कालेन नाम सृष्टिहेतुना कालेन कर्मणः कर्मणा हिरण्यगर्भ अदृष्टेन तदुपकृतत्वात् परिणामः स्वभावतः इति भवति परिणामः स्वभावतः अत्र तसिल् प्रत्यान्तः स्वभावतः स्वभावतः स्वभावात् इति स्वभावतः तसिल् प्रत्ययः भवति अतः स्वभावतः इति भवति तसिः परन्तु अत्र स्वभावात् इति पञ्चम्यर्थः न तसिल् प्रत्ययः आगतः तस्मात् इत्यर्थे तसिल् इति वर्तते परन्तु अत्र तृतीयार्थे इदानीं तसिल् प्रत्यान्तः आगतः एवञ्च विकारस्वभावया मूलप्रकृत्या च सहितात् एनं मूलप्रकृतिः वर्तते मूलप्रकृतेः स्वभावः कः नाम विकारस्वभाव तस्य स्वभावः मूलप्रकृतेः स्वभावः विकारस्वभावः स्वयमेव विकारं प्राप्नोति मूलप्रकृतिः अयं तु मूलप्रकृतेः स्वभावः एवञ्च मूलप्रकृतेः स्वभावो भवति पुरुषाधिष्ठितात् इति अतएव अत्र लिखितं पुरुषाधिष्ठितात् अभूत् इति अयं शब्दः कुतः अत्र लिखितः अन्यथा प्रकृतेः परिणामस्वभावः वर्तते इति उक्तम् एवञ्च प्रकृति परिणामस्वभावत्वं प्रकृतेर्वर्तते अतएव यदा प्रकृतेः परिणामो भवति तदानीं महत्त्वत्वं जायते अत्र विष्णोः कः अवसरः इति प्रश्नः भवति अतः उच्यते तथा न अतएव अत्र उक्तं पुरुषाधिष्ठितात् इति लिखितं पुरुष अधिष्ठितात् इति पुरुषेण विष्णुना अधिष्ठाय शोभ्यमानत्वात् महत्तत्वस्य जन्म अभूत् अर्थात् पुरुषाधिष्ठितात् पुरुषः कः विष्णुः सः मूलप्रकृतिं प्रविष्टवान् मूलप्रकृतिं प्रविश्य शोभयामास एवं प्रकृतेः परिणामस्वभावोऽपि वर्तते विष्णु तदन्तः प्रविष्टवान् शोभयामास तत्र अतएव प्रकृतिसकाशात् महत्तत्वं समजनि इत्युच्यते महत्तत्वस्य उत्पत्तिः सञ्जाता महत्तत्वं किम् इति चेत् चतुर्मुखब्रह्मणः देहस्थानीये वर्तते महत्तत्वम् अहङ्कारतत्वं शिवस्य शरीरस्थानम् महत्तत्वं पुनः चतुर्मुखब्रह्मणः शरीरस्थाने वर्तते महत्तत्वं तादृशमहत्तत्वस्य जन्म अभूत् एवञ्च प्रकृतिसकाशात् महत्तत्वस्य यदा उत्पत्तिः भवति तत्र कारणं किम् इति चेत् प्रथमतः गुणव्यतिकरः गुणानां व्यतिकरः अर्थात् विषमा अवस्था तस्मात् अव्यक्तात् इति वा अतः गुणकालस्वभावेभ्यः ईशेनाधिष्ठितत्वतः जगदादिमहत्तत्वम् अभूत् तस्य इच्छया हरेः इति अत्र लिखितम् एवञ्च
भगवदिच्छयैव आचार्यैः एतद् उक्तं भगवदिच्छयैव हरेः इच्छया एव जगदादि महत्तत्वम् अभूत् महत्तत्वस्य सृष्टिः अभूत् ईशेन अधिष्ठितत्वतः स्वयं प्रकृतिमध्ये भगवान् विष्णुः अधिष्ठितो वर्तते तत्र स्थित्वा सः क्षोभयामास अपि च गुणकालस्वभावेभ्यः गुणस्य कालस्य स्वभावस्य च एतदपि कारणं भवति अतः गुणकालस्वभावेभ्यः ईशेन अधिष्ठितत्वतः एतत् महदात्मकं जगत् उत्पन्नम् एवञ्च स्वयं प्रकृतिपरिणामत्वं नास्ति इत्युच्यते एवञ्च त्रिगुणवैषम्यात् कालकर्मप्रभावेन प्रकृत्या महत्तत्वं समजनि महत्तत्वस्य उत्पत्तिः सञ्जाता इत्युच्यते महतस्तु विकुर्वाणात् रजसत्वोपबृंहितात् तमप्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः अनन्तरं पुनः उच्यते सत्वगुणेन रजोगुणेन च पूर्णं वर्तते महत्तत्वम् एवञ्च महत्तत्वस्य सकाशात् अहङ्कारतत्वं समुत्पन्नम् तत्रापि तमोगुणः कदाचित् सत्वगुणस्य कार्यं प्रतिबध्नाति तत्र तमोगुणः वर्तते तमोगुणः कदाचित् सत्वगुणस्य यत् कार्यं भवति तत् प्रतिबध्नाति महत्तत्वे अहङ्कारतत्वादपि तमोगुणस्य आधिक्यं वर्तते परन्तु सत्वगुणस्य यत् कार्यं वर्तते तत्कार्यं तमोगुणः न प्रतिबध्नाति अहङ्कारतत्वे अधिकतमो गुणः इति वदन्ति तथा न यद्यपि महत्तत्वे एव अहङ्कारतत्वापेक्षया तमोगुणः आधिक्यं प्राप्नोति तथापि सत्वगुणस्य कार्यं महत्तत्वे भवति सत्वगुणस्य कार्यं यद्वर्तते तत् महत्तत्वे पुनः कदाचित् सत्वगुणस्य कार्यं प्रतिबध्नाति सर्वदा न प्रतिबध्नाति अहङ्कारतत्वात् मनसः इन्द्रियाणां तन्मात्राणां च जननं भवति सृष्टिक्रमः उच्यते इदानीं तदेव अत्र पुनः विशदरूपेण उच्यते तुशब्देन कालादिकम् अनुकर्षति कालकर्मस्वभावेभ्यः विकुर्वाणात् रजः सत्वोपबृंहितात् सत्वेन अनुस्यूतरजोगुणेन प्रवृद्धात् महत्तत्वात् तमप्रधानः तत्त्वविशेषः अभवत् इत्यन्वयः तदेव उच्यते इदानीं कालात् गुणव्यतिकरात् परिणामस्वभावतः कर्मणो जन्म महता पुरुषादधिष्ठितादभूत् महतस्तु विकुर्वाणात् रजस्तत्त्वोपबृंहितात् तमप्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः इति लिखितम् एतत् सर्वम् अत्र उच्यते अत्र किम् उच्यते अत्र महतस्तु इति वर्तते तुशब्देन कालस्यापि अत्र अनुकर्षः क्रियते एवञ्च महतस्तु महतः अर्थात् कालकर्मस्वभावेभ्यः विकुर्वाणात् रजसत्व उपबृंहितात् सत्वेन अनुस्यूत रजोगुणेन प्रवृद्धात् महत्तत्वात् इत्यर्थः महतः इत्यस्य महत्तत्वात् इत्यर्थः न केवलं महत्तत्वात् इत्यर्थः पूर्वं यदुक्तं कालकर्मस्वभावेभ्यः विकुर्वाणात् इति यद्वर्तते विकुर्वाणात्
रजः सत्व उपबृंहितात् रजसत्वोपबृंहितात् सत्वेन अनुस्यूत रजोगुणेन प्रवृद्धात् महत्तत्वात् इत्यर्थः। एतस्मात् महत्तत्वात् विकर्वाणात् रजसत्वोपबृंहितात् तमःप्रधानस्त्वभवत् इति लिखितम्। तमःप्रधानः तत्त्वविशेषः अभवत् इति अन्वयः अत्र। परन्तु द्वितीयः तु शब्दः वर्तते अत्र। रजसस्तु रजस्तत्त्वोपबृंहिता तमप्रधानस्तु अभवत्, प्रधानः तु अभवत् इति पुनः अत्र तु इति वर्तते। तस्य अर्थः कः इति चेत् महत्त्वत्वम् अपेक्ष्य तमप्रधानत्वं न इतरापेक्षया इत्यर्थः। एवञ्च महत्तत्वापेक्षया महत्तत्वम् इति यद्वर्तते तदपेक्ष्य तमप्रधानत्वम् अहङ्कारतत्त्वे उक्तम्। तदपेक्षया सत्त्वप्रधान एव इति इत्यस्मिन्नर्थे। एवञ्च इतोपि तमः प्रधानत्वम् अत्रापि तमःप्रधानत्वम् इति यदुच्यते तदौपचारिकम् इति वक्तव्यम्। अतः उत्तरत्र उच्यते द्रव्यज्ञानक्रियात्मकः इति उच्यते। द्रव्याणि अर्थात् पंचमहाभूतानि, अनन्तरं द्रव्य ज्ञानं नाम किं? ज्ञानं नाम ज्ञानेन्द्रियाणि, क्रिया नाम किं? क्रिया नाम कर्मेन्द्रियाणि। एवञ्च पंचमहाभूतानि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि च आत्मा स्वरूपं यस्य सः द्रव्यज्ञानक्रियात्मकः तमः प्रधानः अभूत् इत्यर्थः। एवञ्च अत्र किमुच्यते इदानीं? महतस्तु विकुर्वाणात् रजसत्वोपबृंहितात् तमःप्रधानत्ववत् द्रव्यज्ञानक्रियात्मकः इत्यनेन किमुक्तम् इति चेत् सत्व रजसत्वोपबृंहितात् सत्वगुणेन रजोगुणेन च परिपूर्णं जातं यत् महत्तत्वं तस्मात् महत्तत्वात् विकुर्वाणात् अहङ्कारतत्वं समभूत् इत्यर्थः। अहङ्कारतत्वस्य उत्पत्तिः। तत्र पुनः तमोगुणः कदाचित् सत्वगुणस्य कार्यं प्रतिबध्नाति। कुत्र? अहङ्कारतत्वे। महत्तत्वे अहङ्कारतत्वादपि तमोगुणः भवति, परन्तु सत्वगुणस्य प्रतिबन्धं न करोति। कुत्र? महत्तत्वे। महत्तत्वेपि तमोगुणः वर्तते, परन्तु अधिकतमोगुणः अहङ्कारतत्वे यावान् तमोगुणः वर्तते तदपेक्षया महत्तत्वे पुनः अधिकतमोगुणः वर्तते। परन्तु सत्वगुणस्य यत् कार्यं वर्तते महत्तत्वे तत् कार्यं सत्वगुणस्य कार्यं तमोगुणः कदापि न प्रतिबध्नाति। परन्तु अहङ्कारतत्वे महत्तत्वापेक्षया किञ्चित् न्यूनः तमोगुणः वर्तते, परन्तु अहङ्कारतत्वे पुनः विद्यमानः यः तमोगुणः स तु तमोगुणः सत्वगुणस्य कार्यं प्रतिबध्नाति इति उच्यते। एवञ्च एतदेव महत्तत्वस्य अहङ्कारतत्वस्य च वैलक्षण्यं भवति। एवञ्च अहङ्कारतत्वात् किं जायते उत्तरत्र इति चेत् अहङ्कारतत्वे त्रयः भागाः सन्ति। अहङ्कारतत्वे अर्थात् वैकारिकः, वैकारिक अहङ्कारः, तामसिकः, सात्विकः इति अहङ्कारतत्वे त्रयः भागाः सन्ति। तत्र तामसिकाद् अहङ्कारात् किं भवति? पञ्चतन्मात्राणि जायन्ते। पञ्चतन्मात्रेभ्यः पञ्चभूतानि जायन्ते। एवञ्च तत्र सात्विकात्
अहङ्कारतत्त्वात् मनसः उत्पत्तिर्भवति एवञ्च इन्द्रियाणाम् उत्पत्तिर्भवति इत्येतत् सर्वं तदेव उक्तम् एवञ्च तदेव उक्तं द्रव्यज्ञानक्रियात्मकः इति द्रव्यज्ञानक्रियात्मकः इत्यस्य तदेव उक्तम् अतः तमः प्रधानः अभवत् इति कुतः उक्तम् इति चेत् तदेव महत्तत्वम् अपेक्षया तमोगुणः यद्यपि अहङ्कारतत्त्वे प्रधानतया वर्तते अथापि सत्त्वगुणस्य अहङ्कारतत्त्वे अधिकतया वर्तते परन्तु वर्तते न इतरापेक्षया अतः तदपेक्षया सत्त्वप्रधानः एव अनन्तरं महत्तत्त्वम् अपेक्षया तमप्रधानत्वं न इतरापेक्षया इति एतत् सर्वम् उक्तम् एवञ्च अत्र द्रव्याणि इति द्रव्यज्ञानक्रियात्मकः इति शब्देन पुनः अहङ्कारतत्त्वे वैकारिक अहङ्कारः तैजस अहङ्कारः तामसिक अहङ्कारः इति यश्च भागत्रयं यद् उच्यते तत्र तस्मात् पुनः एतेषाम् उत्पत्तिः मनसः इन्द्रियाणां तत्रापि ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां उत्पत्तिर्भवति अपि च मनसः उत्पत्तिर्भवति इत्येतत् सर्वम् अपि च तन्मात्राणि जायन्ते तन्मात्राणि इत्यस्य अर्थः कः इति चेत् पञ्चभूतानां यत् सूक्ष्मरूपत्वं वर्तते तस्य तन्मात्रम् इति नामधेयम् एवञ्च शब्दः स्पर्शः अनन्तरं रूपम् अनन्तरं रसः गन्धः इति पञ्चतन्मात्राणि वर्तन्ते पञ्चतन्मात्राणाम् उत्पत्तिरपि अहङ्कारतत्त्वात् भवति सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा तदेव उत्तरत्र उच्यते वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिक्रियाशक्तिः ज्ञानशक्तिरिति प्रभोः इत्यादिकम् उच्यते हरये नमः श्रीकृष्णार्पणमस्तु हरे नमः धन्यवादः